भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दूरादेव पलायन्ते दत्तात्रेयं नमामि तम्। यन्नाम स्मरणाद्दैन्यं पापं तापश्च नश्यति भीतिग्रहात् दुःस्वप्नं दत्तात्रेयं नमामि तम्। दद्गुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्त्यन्येऽपि रोगाश्च दत्तात्रेयं नमामि तम्। संगजादेशकालोत्था अपि सांक्रमिका गदाः शाम्यन्ति यत्स्मरणतो दत्तात्रेयं नमामि तम्। सर्पवृश्चिकदष्टानां विषार्थानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामि तम्। त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नाम क्रूरभीतिघ्नं दत्तात्रेयं नमामि तम्। वैर्यादिकृतमन्त्रादिप्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामि तम्। यच्छिष्यस्मरणात् सद्यो गतनष्टादिलभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामि तम्। जयलाभयशः कामधातुर्दत्तस्य यः स्तवं भोगमोक्षप्रदस्येमं पठेद्दत्तप्रियो भवेत् इति श्रीवासुदेवानन्द सरस्वती विरचितं दत्तस्तवस्तोत्रं सम्पूर्णम्।